आप्यायस्व समेतु ते विश्वतः सोमवृष्णियो भवावाजस्य संगधे योगेश्वरो महासेनो कार्तिकेयो अग्निनन्दनः स्कन्दः कुमारः सेनानीः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडच्च ब्रह्मचारीश्चिद्वजः तारकारी उमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धः सारस्वतो गुहः सनत्कुमारो भगवान् भोगो मोक्षफलप्रदः। ओम आप्यायस्व समेतु ते विश्वतः सोमवृष्णेयं भवावाजस्य संगधे श्रीवल्लीसेना समेता सुब्रह्मण्येश्वर स्वामिने नमो नमः। क्षीरस्नानं समर्पयामि। क्षीरस्नानानन्तरे उद्बोधकस्नानं समर्पयामि। ओम दधिक्रावण्णाकारं विष्णोरस्वस्य वाजनः सुरभिनो मुखाकरत्प्रण आयुगं शतहर्षतो श्रीवल्लीसेना समेता सुब्रह्मण्येश्वर स्वामिने नमो नमः। दध्नास्नानं समर्पयामि। दधिस्नानानन्तरे उत्तरस्नानं समर्पयामि। ओम शुक्रमसि ज्योतिरसि तेजोसि देवो वसविदोत्पन्नाच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः श्रीवल्लीसेना समेता सुब्रह्मण्येश्वर स्वामिने नमो नमः। आज्यस्नानं समर्पयामि। आज्यस्नानानन्तरे उत्तरशुद्धोदकस्नानं समर्पयामि। ओम मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्णः सन्तोषधे मधुनक्तमतोषे मधुवत्पार्थिवगं व्रजः मधुज्जौरस्तुनः पिताः मधुमान्नो वनस्पतिर्मधुमागमस्तु सूर्यः माध्वीर्गावो भवन्तु नः। मधु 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 श्रीवल्लीसेना समेता सुब्रह्मण्येश्वर स्वामिने नमो नमः। मधुना स्नानं समर्पयामि। मधुस्नानानन्तरं समर्पयामि। ओम स्वादुः पवस्य दिव्याय जन्मने स्वादुरिन्द्राय सुहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागमधाभ्यः श्रीवल्लीसेना समेता सुब्रह्मण्येश्वर स्वामिने नमो नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानानन्तरं समर्पयामि। ओम या फलनीर्या फलायाश्च पुष्पिणेः बृहस्पति प्रासूतास्तानो मुञ्चन्तो हगं हसः या भरणीर्या फलायाश्च पुष्पिणेः बृहस्पति प्रासूतास्तानो मुञ्चन्तो हगं हसः श्रीवल्लीसेना समेता सुब्रह्मण्येश्वर स्वामिने नमो नमः। फलोदकस्नानं समर्पयामि। घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः। वल्लीसेना समेता सुब्रह्मण्येश्वर स्वामिने नमो नमः। पञ्चामृताभिषेकानन्तरे दिव्यमंगलनीराजनं दर्शयामि। घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे शक्तिहस्ताय धीमहि तन्नो षण्मुखः प्रचोदयात्। श्रीवल्लीसेना समेता सुब्रह्मण्येश्वर स्वामिने नमो नमः। भस्मोदकाभिषेकान् समर्पयामि। गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्करीषिणीं ईश्वरीकं सर्वभूतानां त्वामेव पक्वय्य श्रियो श्रीवल्लीसेना समेता सुब्रह्मण्येश्वर स्वामिने नमो नमः। गन्धाभिषेकां धारयामि। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पवान् प्रजावान् पशुमान् भवति श्रीवल्लीसेना समेता सुब्रह्मण्येश्वर स्वामिने नमो नमः। पुष्पोदकस्नानं समर्पयामि। पुष्पोदकस्नानानन्तरे समग्रियं मृतपुञ्जशुभ्रं यज्ञोपवीतं बलमस्तु तेजः